श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं 49 सर्गः। फलस्तु ततः शक्रो देवानग्निपुरोगमान् अब्रवीत्रस्तनयनः सिद्धगन्धर्वचारणान् कुर्वता तपसो विघ्नं गौतमस्य महात्मनः क्रोधमुत्पाद्य हि मया सुरकार्यम् इदं कृतम् अफलोऽस्मि कृतस्तेन क्रोधात् सा च निराकृता शापमोक्षेण महता तपोस्यापहृतं मया तन्मां सुरवराः सर्वे सर्षिसङ्घाः सचारणाः सुरकार्यकरं यूयं सफलं कर्तुमर्हथ। शतक्रतुर्वचः श्रुत्वा देवाः साग्निपुरोगमाः पितृदेवानुपेत्याहुः सर्वे सह मरुद्गणैः अयं मेषः स वृषणः शक्रो ह्यवृषणः कृतः मेषस्य वृषणौ गृह्य शक्रायाशु प्रयच्छत अफलस्तु कृतो मेषः परां तुष्टिं प्रदास्यति भवतां हर्षणार्थं च ये च दास्यन्ति मानवाः अक्षयं हि फलं तेषां यूयं दास्यथ पुष्कलम् अग्नेस्तु वचनं श्रुत्वा पितृदेवाः समागताः उत्पाट्य मेषवृषणौ सहस्राक्षे न्यवेशयन् तदा प्रभृति काकुत्स्थ पितृदेवाः समागताः अफलान् भुञ्जते मेषान् फलैस्तेषामयोजयन् इन्द्रस्तु मेषवृषणः तदा प्रभृति राघव गौतमस्य प्रभावेण तपसा च महात्मनः तदा गच्छ महातेज आश्रमं पुण्यकर्मणः तारयैनां महाभागाम् अहल्यां देवरूपिणीम् विश्वामित्रवचः श्रुत्वा राघवः सह लक्ष्मणः विश्वामित्रं पुरस्कृत्य आश्रमं प्रविवेशः ददर्श च महाभागां तपसा द्योतितप्रभां लोकैरपि समागम्य दुर्निरीक्षां सुरासुरैः प्रयत्नान् निर्मितां धात्रा दिव्यां मायामयीमिव धूमेनाभिपरीताङ्गीं दीप्तामग्निशिखामिव स तुषारावृतां साभ्रां पूर्णचन्द्रप्रभामिव मध्येऽम्भसो दुराधर्षां दीप्तां सूर्यप्रभामिव सा हि गौतमवाक्येन दुर्निरीक्ष्या बभूवः त्रयाणामपि लोकानां यावत् रामस्य दर्शनं शापस्यान्तमुपागम्य तेषां दर्शनमागता राघवो तु तदा तस्याः पादौ जगृहतुर्मुदा स्मरन्ती गौतमवचः प्रतिजग्राह साहितौ पाद्यमर्घ्यं तथातिथ्यं चकार सुसमाहिता
प्रतिजग्राह काकुत्स्थो विधिदृष्टेन कर्मणा। पुष्पवृष्टिर्महत्यासीत् देवदुन्दुभिः स्वनैः गन्धर्वाप्सरसां चैव महानासीत् समुत्सवः। साधु साध्विति देवास्ताम् अहल्यां समपूजयन् तपोबलविशुद्धाङ्गीं गौतमस्य वशानुगाम्। गौतमोऽपि महातेजा अहल्या सहितः सुखी रामं सम्पूज्य विधिवत् तपस्तेऽपि महातपाः। रामोऽपि परमां पूजां महामुनेः सकाशात् विधिवत् प्राप्य जगाम मिथिलां ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 49 सर्गः।